श्री अनन्तपद्मनाभा मङ्गलस्तोत्रम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीशेषशायिने अनन्तपद्मनाभाय मङ्गलम् स्यानन्दूरपुरीभाग्य भव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे समेताय पद्मनाभाय मङ्गलम् श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुदेहतटे रमया अशेषचिदचिद्वस्तु शेषिने शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलम् यत्पदम् परमम् सेव्यम् सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम् पौत्रादिशालिने, पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम् दिवाकरायतीशान पद्मभानवे, परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम् प्रबन्धोक्ति प्रथीताय परमात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम् वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये दायास्तु, पद्मनाभाय मङ्गलम् सौन्दर्य सौवर्ण सुषुमाजुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम् अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नि... त्य श्रीः नित्यमङ्गलम् इति श्री अनन्तपद्मनाभः मङ्गलस्तोत्रम्